येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। इदानीं वयम् आरम्भं कुर्मः। गतदिवसे अस्माकं विषयः आसीत् निरञ्जन स्क्रीन् शेरिङ्ग् आप्शन् ददातु। ददामि। तर्हि गतदिवसे वयं द्वित्रिवार्तिकानि दृष्टवन्तः। अनन्तरं दित्यादित्यादित्यप्रत्युत्तरपदान्यः इति सूत्रं दृष्टम् अस्माभिः। तदनन्तरम् अस्माभिः द्वित्रिवार्तिकानि वयं पठितवन्तः। यमाच्छ इति एकं वार्तिकं नास्ति, तद् यमाच्छ इति एकं वाक्यं पठितवन्तः। तदनन्तरम् एकनिमेषः यस् ओके एतदेव चलति। तर्हि तदनन्तरम् एकवारं पुनस्मरणार्थं पृथिव्या ज्ञानौ इति एकं सूत्रं वयं वार्तिकं पठितवन्तः। तदनन्तरं देवाद्यञौ इति वार्तिकं। तदनन्तरं बहिषष्टिलोपो यञ् च इति बहिषः टिलोपः यञ् च इति वार्तिकं। तदनन्तरम् ईकच्छ इति वार्तिकम्। अनन्तरं पुनः वाहीकः इति तावत्पर्यन्तं वयं तद् पठितवन्तः। ह्यः निरञ्जन भवान् मह्यं किञ्चित् तस्य प्रक्रियाः भवता प्रेषिताः आसीत्। तत् सम्यक् अस्ति। तद् भवान् गणे अपि स्थापयितुं शक्नोति, अन्येपि द्रष्टुं शक्नोति। तत्र अग्रिमं वयम् अग्रे गच्छामः। स्थाम्नः अकारः, स्थाम्नोकारः इति अग्रिमं वार्तिकम्। इदानीम् इतोपि द्वित्रिवार्तिकानि इतोपि सन्ति। तदनन्तरं पुनः सूत्राणाम् आरम्भः भवति। अस्मिन् प्रकरणे किञ्चित् वार्तिकानां संख्या किञ्चित् अस्ति अधिका। तत्र अग्रिमवार्तिकमस्ति किं स्थाम्नः अकारः इति। स्थाम्नः अकारः इति द्विपदमस्ति। तत्र स्थाम्नः इति शब्दः स्थामन् इति शब्दः अस्ति। स्थामन् इति शब्दस्य स्थितिः इत्यर्थः। स्थामन् इति शब्दस्य स्थितिः इत्यर्थः। भवन्तः प्रसिद्धं नाम तद् जानाति, अश्वत्थामा इति शब्दः। अश्वत्थामा इति शब्दः भवति। अश्वस्य किं वदति, तस्य अश्वस्य किं स्थामन् इति, अश्वस्य इव स्थामन् इति अस्ति। अश्वस्य इव स्थामा, अश्वत्थामा स्थितिः इत्यर्थः। अश्वस्य स्थितिवैशिष्ट्यं नाम अश्वः तु कियान्तं कालमपि स्थातुं शक्नोति। अश्वः तु सामान्यतः 1 घण्टा वा घण्टाद्वयोः उपरि तु तद् विश्रान्तिं न स्वीकरोति। अर्थात् 22 अवर्स् पर्यन्तम् एकदिनम् अश्वः स्थातुं शक्नोति। तस्य पादाभ्यां शक्तिः, तस्य पादानां शक्तिः। तर्हि तत्र अश्वस्य इव स्थितिः, अश्वस्य इव स्थामा इति अश्वत्थामा इति अस्ति। तत्र अश्वत्थामा इत्यत्र स्थामा इत्यस्य सकारस्य तत्र निपातित तकारः, तत्र सकारस्य स्थाने तकारः भवति अश्वत्थामा इति। मूलतः अश्वस्थामा भवति, तस्य सकारस्य स्थाने तकारः भवति। अयं निपातितः तकारः प्रशोदरादित्वात् इति अस्ति। प्रशोदरादित्वात् प्रशोदरादिगणे भवति। प्रशोदरादिगणे बहवः एतादृशाः शब्दाः सन्ति। तत्र केचन शब्दवर्णविकाराः निपातिताः सन्ति। अर्थात् तस्य कृते विशेषसूत्राणि सन्ति। तत्र एवमेव प्रयोगः इति निपातितशब्दाः भवन्ति। तत्र अश्वत्थामा शब्दस्य तत्र सकारस्य तकारः अपि निपातितः तकारः। कुत्रचित् बहु ध्वनिः श्रूयते। कृपया भवन्तः मैक् म्यूट् कुर्वन्तु। कृपया मैक् म्यूट्। यस्य गृहे यत्र ध्वनिः अस्ति ते म्यूट् कुर्वन्तु। अन्ये ध्वनौ स्थापयितुं शक्नुवन्ति, चिन्ता नास्ति। यत्र भवतां प्रदेशस्य कोलाहलः यदा समाप्तः भवति पुनरुद्घाटितुं शक्यते। स्थाम्नः अकारः इति।
तत्र स्थाम्नः स्थामन् इति शब्दात् किं भवति स्थामन् इति शब्दात् अपत्यार्थे प्राग्दीव्यतीयेषु अर्थेषु तत्र किं भवति इति स्थामन् शब्दात् अकार प्रत्ययः प्राग्दीव्यतीयेषु अर्थेषु वाच्यः इति वार्तिकस्य अर्थः पश्यतु अत्र वार्तिकस्य अर्थः बालमनोरमायां दत्तमस्ति भवन्तः अत्र द्रष्टुं शक्नुवन्ति स्थाम्न इति स्थामन् शब्दात् अकार प्रत्ययः प्राग्दीव्यतीयेषु अर्थेषु वाच्यः इति अर्थः इति एतस्य अर्थः स्थामन् शब्दात् अकार प्रत्ययः प्राग्दीव्यतीयेषु अर्थेषु वाच्यः इति अयं प्रत्ययः अण् प्रत्ययस्य अपवाद प्रत्ययः प्राग्दीव्यतो अण् इति सूत्रेण यः अण् प्रत्ययः विहितः तस्य अपवाद प्रत्ययः एषः अण् प्रत्ययस्य अपवादः एषः राइट अग्रे गच्छामः तस्य प्रक्रियां पश्यामः वयम् इदानीं तस्य प्रक्रिया अस्ति तत्र अश्वत्थाम्नः अपत्यम् इत्यर्थे तत्र किं भवति अश्वत्थामा शब्दस्य विषये अहम् उक्तवान् तद् तत्र पश्यतु मनोरमायां तदपि दत्तमस्ति मनोरमा सर्वदा उपकारिका भवति पश्यतु अश्वस्य इव स्थामा स्थितिः यस्य इति विग्रहः अश्वस्य इव स्थामा अश्वत्थामा इति तत्र उपरि अपि दत्तमस्ति तत् पृषोदरादित्वाद् सस्यतः इति तत्रापि टेक्स्ट मध्ये अपि अस्ति पश्यतु अत्र पृषोदरादित्वाद् सस्यतः पृषोदरादिगणा पठितत्वाद् तत्र सकारस्य स्थाने तकारः इत्यर्थः शब्दः अस्ति अश्वत्थामः इति शब्दः अश्वत्थामः इत्युक्ते तस्य अर्थः कः अश्वत्थाम इत्युक्ते अश्वत्थाम्नः अपत्यादि अश्वत्थाम्नः अपत्यादि अश्वत्थाम्नः अपत्यमस्ति वा इति भिन्नविषयः एवं प्रयोगः अश्वत्थाम्नः तत्र वस्तुतः भवन्तः इतिहासः न द्रष्टव्यः अत्र अयं शब्दः अस्ति शब्दस्य प्रयोगे एवं भवति इति नियमः अन्यथा कोऽपि मां पृच्छति महोदय अश्वत्थामा विवाहितः वा इति तस्य अपत्यमस्ति वा इत्यादिकं न पृच्छतु प्राग्दीव्यतीयेषु अर्थेषु इति उक्तवान् तस्य निवासः अपि भवितुमर्हति तस्य तेन कृतमिति किमपि भवितुमर्हति तत्र प्राग्दीव्यतीयेषु अर्थेषु इति अहम् उक्तवान् तेन अपत्यादि अर्थेषु इति अपत्यादि अस्ति केवलम् अपत्य इति न स्वीकरणीयम् अहं सर्वदा वदामि सन्दर्भानुसारं शब्दानाम् अर्थः स्वीकरणीयः सर्वत्र अपत्यार्थः इति नास्ति प्राग्दीव्यतीये तेन कारणेन आचार्यः किं वदति प्राग्दीव्यतीयेषु अर्थेषु इति न तु केवलम् अपत्यार्थे इति न वदति अपत्याद्यर्थेषु इति वदति तत्रापि अपत्याद्यर्थेषु तर्हि अश्वत्थामन् इति शब्दः अश्वत्थामन् शब्दात् पुनः किं भवति किञ्चित् प्रक्रियां श्रावयति माम् अश्वत्थामन् इति शब्दः भवति अश्वत्थामन् इति शब्दात् किं भवति षष्ठ्यन्तशब्दः अश्वत्थाम्नः इति षष्ठ्यन्तशब्दः सुबोधातु प्रातिपदिकयोः इति तत्र षष्ठी प्रत्ययस्य लोपः भवति लोपः भवति तत् सर्वत्र अस्ति इति कृत्वा अहं वारं वारं न वदामि यदा अश्वत्थाम्नः इति दृश्यते श्रूयते तर्हि अश्वत्थाम्नः अश्वत्थामन् ङस् इति भवति ङस् इति यत्र यत्र विभक्तिप्रत्ययः भवति तस्य सुबोधातु प्रातिपदिकयोः इति तस्य लोपः भवति तत् पूर्वं समासप्रकरणेपि अस्माभिः दृष्टमस्ति इति कृत्वा तस्य पुनः वारं वारं विषयद्वयम् अहम् अधिकं न प्रतिपादयामि एकं तु एतादृशम् अर्थात् सुबोधातु प्रातिपदिकयोः इत्यादिकम् अहं न वदामि तद् अवगन्तव्यं भवता प्रातिपदिकपर्यन्तमेव अहं वदामि प्रातिपदिकोत्तरविधयः तु पूर्वम् आगताः इति कृत्वा पुनः तस्य प्रक्रियाः तदर्थं सूत्राणि अपि विवरणं कर्तुम् अहं न शक्नोमि तावान् अत्र अस्माकम् एतत् न भवति तत्र तदर्थम् एक एव उपायः सन्ति भवन्तः गणे प्रष्टुं शक्नुवन्ति गणे अन्यछात्राः तस्य उत्तरं वदेयुः यदि कस्यापि प्रातिपदिकानन्तरं प्रातिपदिकोत्तरं विभक्तिकार्ये कुत्रचित् संशयः भवति भवन्तः यदा गृहे उपविश्य पश्यन्ति तं संशयः भवति अत्र केन सूत्रेण किं कार्यं भवति इति भवन्तः गणे प्रष्टुं शक्नुवन्ति ये छात्राः जानन्ति ते तस्य उत्तरं लिखेयुः अनन्तरं यत्र कुत्रापि न्यूनता अस्ति चेत् अहं तत्र सूचयामि तद् मम अन्येषां छात्राणां कार्यं संशयनिवारणमिति प्रातिपदिकपर्यन्तम् अहं विवरणं करिष्यामि रैट् एतद् अग्रे वदतु तर्हि अश्वत्थाम्नः अश्वत्थामन् इति शब्दः
अश्वत्थामन् इति शब्दात् अ इति प्रत्ययः अनेन वार्तिकेन तर्हि अश्वत्थामन् अ इति भवति चेत् तत्र किं भवति तत्र तत्र टेः लोपः भवति टिलोपः भवति अश्वत्थामन् इति नकारान्त शब्दः अनन्तरं तद्धित प्रत्ययः परे अस्ति इति कृत्वा तत्र किं भवति नस्तद्धिते इति सूत्रेण तत्र टेः लोपः भवति तर्हि अश्वत्थाम अ इति भवति अश्वत्थाम अ अश्वत्थाम इति भवति किं भवति अश्वत्थाम पुनः ततः सुप्रत्यये ऋत्वे विसर्गे किं भवति अश्वत्थामः इति रूपं भवति तत्र तत् प्रथमं रूपं तत्र दत्तमस्ति अश्वत्थामः इति तर्हि अश्वत्थाम्नः अपत्याद्यर्थे अश्वत्थामः इति रूपं भवति प्रचोदरादित्वात् सस्यतः अग्रिमं वार्तिकमस्ति एतस्मिन्नेव एतत् शब्दमेव तत्रैव किञ्चित् अनुवर्तते आचार्यः भवार्थे तु लुक् वाच्यः इति वार्तिकं किं वार्तिकमस्ति भवार्थे तु लुक् वाच्यः इति वार्तिकं भवार्थे तत्र भव इति अथवा तत्सम्बन्धी इत्याद्यर्थे किं भवति लुक् वाच्यः इति उक्तं लुक् वाच्यः इत्युक्ते किं लुक् लोपः भवति इति अर्थात् प्राग्दीव्यतीयेषु अर्थेषु किं भवति तत्र अप्रत्ययः भवति इति उक्तं तदनन्तरं तत्र आचार्यः वदति तत्र विशेषरूपेण भवार्थे अश्वत्थामन् इति शब्दात् यः अप्रत्ययः आगतः तस्य अप्रत्ययस्य लुक् लोपः भवति इति अस्ति लुक् लोपः भवति इति कस्मिन् अर्थे एकस्मिन् अर्थे भवार्थे तर्हि अन्य अर्थेषु अश्वत्थामन् इति शब्दात् अ इति तद्धित प्रत्ययः भवति परन्तु तत्र अश्वत्थामन् इति शब्दात् यदि भवार्थः भवति तत्र भवः इति भवार्थः भवति चेत् तस्य अकारस्य अप्रत्ययस्य लुक् लोपः भवति इति तर्हि विशिष्टं रूपं भवति भिन्नं रूपं भवति तत्र तदेव तत्र पश्यतु भवार्थे तु लुक् वाच्यः इति तत्र तत्र अकार प्रत्ययस्य इति शेषः इति बालमनोरमां पश्यामः बालमनोरमायां पश्यतु तत्र पश्यतु अश्वत्थाम इति साम्न इति तत्र अग्रिमं वार्तिकं किमस्ति तत्र प्रत्यय अश्वत्थामात् इति टिलोपः अत्र नास्ति इति मन्ये अश्वत्थाम अस्तु अस्तु टेक्स्ट् मध्ये एव पश्यामः तत्र भवार्थे तु लुक् वाच्यः तर्हि वार्तिकस्य अर्थः अस्ति भवार्थे किं भवति इति तत्र भवार्थे यः अप्रत्ययः विहितः प्राग्दीव्यतीयेषु अर्थेषु यः अप्रत्ययः विहितः तस्य लुक् लोपः भवति इति अप्रत्ययस्य लोपः भवति इति भवार्थे तर्हि तत्र किं भवति अश्वत्थामन् इति तत्रापि शब्दः तत्र भव इत्यर्थे अथवा किं वदामः तत्र अश्वत्थाम्नः सम्बन्धित इत्यर्थे तत्र भव इत्यर्थे भव वा तस्मात् जातः इति वा यस्मिन् एक भवार्थे किं भवति अश्वत्थामन् इति शब्दात् पूर्वं तु अप्रत्ययः भवति स्थामन् शब्दात् पूर्ववार्तिकेन स्थाम्नः अकारः इति पूर्ववार्तिकेन तत्र किं भवति तत्र तु अप्रत्ययः भवति तस्य अप्रत्ययस्य किं भवति भवार्थे तु लुक् वाच्यः इति वार्तिकेन तस्य किं भवति अप्रत्ययस्य लोपः भवति अप्रत्ययस्य लुक् लोपः भवति लुक् लोपः भवति चेत् लुक् लोपस्य वैशिष्ट्यं नाम तत्र प्रत्ययलोपे प्रत्ययलक्षणम् इति नास्ति लुक् लोपस्य एवमस्ति खलु प्रत्ययलोपे प्रत्ययस्य लुक्ष्लु लुपः इति अस्ति एकं सूत्रं प्रत्ययस्य लुक्ष्लु लुपः लुक् लु लु लुमताः प्रत्यय लुमताः इति वदन्ति एते लुमताः इत्युक्ते लुमान् लुमन्तौ लुमन्तः लुमान् इत्युक्ते यस्मिन् लोपे लोपविधायकसंज्ञायाम् अथवा लोपसूचकसंज्ञायां ल भवति तद् लु भवति तद् लुमान् भवति लु अस्मिन् अस्ति इति लुमान् तस्य बहुवचनं लुमन्तः
यदि यदा इत्तिति अस्ति, इत्तिति यत्र भवति, इत्संज्ञा यत्र भवति, तत्र तु प्रत्ययलोपे प्रत्ययलक्षणम् अस्ति। इत्संज्ञालोपः भवति चेदपि तत्र प्रत्ययः अस्ति इत्येव प्रत्ययलोपे प्रत्ययलक्षणम् अस्ति। परन्तु यत्र यत्र लुघटितलोप सूचना भवति, अर्थात् लुक्, श्लु, लुप् इत्यादि यत्र भवति तत्र तु प्रत्ययलोपे प्रत्ययलक्षणं नास्ति इत्यर्थः। तेन तत्र लुक् लोपः इति आचार्यः कुत्रचित् लुक् लोपः विधीयते। तत्र पश्यतु इदानीं किमस्ति तत्र अहं केवलं एतत् सर्वं प्राथमिकनियमाः, परन्तु केचन मम पूर्वतन छात्राः अपि अत्र वर्गे सन्ति इति कृत्वा तेषां कृते अहं किञ्चित् एतत् उक्तवान्। अनन्तरं ये व्याकरणेतरछात्राः अपि अत्र सन्ति इति कृत्वा, ये व्याकरणछात्राः न इति कृत्वा एतत् विवरणम् उक्तवान्। अग्रे गच्छामः। तर्हि अश्वत्थामन् अप्रत्ययस्य लोपः जातः अनेन वार्तिकेन। लुक् लोपः भवार्थे तु लुक् वाच्यः इति लोपः जातः। तर्हि तत्र पुनः अश्वत्थामन् इति भवति। तर्हि प्रातिपदिकम् अश्वत्थामन्, अश्वत्थामन् इति प्रातिपदिकं, सुप्रत्ययः, तदनन्तरं प्रक्रियाः भवन्ति तत्र संयोगता वृद्धि इत्यादिकं भूत्वा अश्वत्थामा, राजन्, राजा इव, राजन् शब्दात् राजा इति भवति। यदा राजा राजानो राजानः इव अश्वत्थामा अश्वत्थामानो अश्वत्थामानः। अग्रे पश्यामः। अग्रिमं वार्तिकगणे इतोपि द्वित्रिवार्तिकानि सन्ति। लोम्नः अपत्येषु बहुषु अकारः इति अप्रत्ययविधायकं वार्तिकं। तद्धितप्रत्ययः अप्रत्ययः। लोम्नः अपत्येषु बहुषु अकारः इति तत्र वार्तिकं किमस्ति। लोमन् शब्दात्, लोमन् इति शब्दः, लोमन् शब्दात् बहुषु अपत्येषु वाच्येषु यत्र बहुवचन विवक्षा भवति, अपत्यानां बहुत्व विवक्षा अस्ति। लोमन् इति शब्दः, लोमन् इति तत्र लोमः इत्युक्ते रोमः, लोम रोम इति रलयोरभेदः। लोमन् इति शब्दात् किं भवति, लोमन् शब्दात् तत्र अपत्यार्थे, परन्तु तत्र बहुवचन विवक्षा यत्र अस्ति तत्र एकस्य अपत्यस्य कृते नास्ति, अपत्यानां बहुत्व विवक्षायां किं भवति, तत्र अप्रत्ययः भवति, बहुषु अकारः। लोमन् इति शब्दः, लोम्नः अपत्येषु, लोम्नः, लोमन् शब्दात् बालमनोरमायाम् अस्य अर्थः अस्ति, भवन्तः द्रष्टुं शक्नुवन्ति। लोमन् शब्दात् बहुषु अपत्येषु वाच्येषु अकारप्रत्ययो वक्तव्यः इत्यर्थः। पश्यतु अत्र लोमन् शब्दात् बहुषु अपत्येषु वाच्येषु अकारप्रत्ययः वक्तव्यः इत्यर्थः इति तत्र दत्तमस्ति। तर्हि तत्र बाह्वादिभ्यश्च इति एकं सूत्रमस्ति, बाह्वादिभ्यश्च, तदग्रे भविष्यति, इदानीं न, अग्रे वयं पठामः। एकः गणः अस्ति, बाह्वादिगणः इति भवति, बाह्वी इति बाह्वादिगणः भवति। बाह्वादिगणे ये शब्दाः भवन्ति तेभ्यः शब्देभ्यः अपत्यार्थे प्राग्दिव्यतीयेषु अर्थेषु इन् इति प्रत्ययः भवति, इन् इति प्रत्ययः भवति। तं सूत्रं वयं बाह्वादि इञो अपवादः इति तत्र दत्तमस्ति। पश्यतु, बाह्वादि इञो अपवादः, बाह्वादिभ्यश्च इति सूत्रम् अग्रे भविष्यति। तस्मिन् सूत्रे तस्मिन् गणे अयं शब्दः अस्ति, तर्हि तत्र इञ् प्रत्ययः विहितः अस्ति, तस्य इञ् प्रत्ययस्य अपवादः अस्ति अयम् अप्रत्ययः इति। बाह्वादि इञः अपवादः इति तद् इञ् प्रत्ययविधायकं सूत्रम् अग्रे भविष्यति, तद् वयम् अग्रे पश्यामः तत् सूत्रम्। इदानीं केवलम् एतत् जानातु, अत्रत्यः अप्रत्ययः तद् इञ् प्रत्ययस्य अपवादप्रत्ययः अस्ति, बाह्वादीनो अपवादः। परन्तु अयं नियमः केवलं यत्र बहुवचन विवक्षा भवति तत्रैव भवति, एकवचन विवक्षायां तद् नास्ति इत्यर्थः। तर्हि तत्र उदाहरणं किमस्ति इति पश्यतु भवन्तः। उडुलोमाः, स्वाभाविकं तत्र तु उदाहरणमपि बहुवचने एव भवति। एतावत्पर्यन्तं वयम् एकवचनं दृष्टवन्तः, परन्तु अत्र वार्तिकनियमः एव यत्र अपत्यानां बहूनां विवक्षा यत्र भवति
यत्र बहुत्वविवक्षा भवति तत्रत्य विषयः उक्तः तेन कारणेन उदाहरणमपि बहुवचनं भवति तत्र किम् उदाहरणमस्ति उडुलोमः उडुलोमाः इति शब्दः उडुलोमाः इति तत्र तत्र किमस्ति उडूनि उडूनि इत्युक्ते नक्षत्राणि उडु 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 इति नक्षत्रः नक्षत्रवाची शब्दः उडु इति नक्षत्रपर्यायी उडुपति उडुपति इत्युक्ते चन्द्रः उडुपति इति तारापति इति उडुपति इति कुत्रचित् काव्येषु उडुपति इति दृश्यते तर्हि अवगन्तव्यं चन्द्रः उडु इति चन्द्रपर्यायवाची क्षम्यतां नक्षत्रपर्यायवाची उडुपति इत्युक्ते चन्द्रः उडूनि अथवा उडूनि इत्युक्ते नक्षत्राणि इव लोमानि यस्य सः उडुलोमा इति अस्ति एकः कस्यचित् ऋषेः नाम अस्ति तत्र एतत् उडुलोमा इति कोऽपि ऋषिविशेषः तस्य अपत्यम् इति विग्रहः तस्य अपत्यम् इति विग्रहः पश्यतु तत्र लोम्नः इति उक्तं तर्हि उडुलोम इति किमर्थम् उदाहरणं दत्तम् इत्युक्ते केवलस्य लोम्नः अपत्ययोग असम्भवात् प्रत्ययविधित्वेपि तदन्तविधि अर्थात् तत्र किमस्ति केवल लोमन् शब्दस्य किं न भवति अपत्यं तु न भवति केवल लोमन् शब्दस्य अपत्यं तु भवितुम् लोमन् शब्दस्य रोमः इत्यर्थः तस्य किम् अपत्यार्थः भवति तेन कारणेन तत्र केनापि प्रकारेण तत्र किं भवति प्रत्ययविधित्वे तदन्तविधित्वम् इति तद् अनिवार्यं विना न भवति तेन कारणेन लोमन् शब्दस्य विहितं यत् कार्यं तद् लोमान्तस्य शब्दस्यापि भवति इत्यर्थः लोमन् शब्दस्य पश्यतु तत्र लिखितं केवलस्य लोम्नः अपत्ययोग असम्भवात् केवलस्य लोमन् शब्दस्य किं न भवति अपत्ययोगः न भवति अपत्ययोगः न भवति इति कृत्वा किं भवति प्रत्ययविधित्वे अपि प्रत्ययविधित्वमस्ति तत्र प्रत्ययविधिः अस्ति किं कः प्रत्ययः अत्र कः प्रत्ययः विहितः किं भवति अकार अप्रत्ययः विहितः सः अप्रत्ययः किं भवति तदन्तविधिरूपेण भवति इत्यर्थः अर्थात् लोमन् शब्दान्त एतस्मात् भवति इति तदन्तविधि रैट् तत्र अग्रे पश्यामः तत्र किमस्ति इदानीं उडुलोमाः इति उडुलोमाः इत्यत्र कथं भवति प्रक्रिया वदन्तु भवन्तः विग्रहवाक्यं किं भवति उडुलोम्नः अपत्यं नास्ति रे अपत्यानि भवन्ति न बहुत्वविवक्षा बहुत्वविवक्षा भवति उडुलोम्नः बहूनि अपत्यानि उडुलोम्नः बहूनि अपत्यानि इत्यर्थे किं भवति तत्र उडुलोमन् शब्दात् अप्रत्ययः उडुलोमन् शब्दात् अप्रत्ययः उडुलोमन् उडुलोमन् इति स्थिते तत्रापि नस्तद्धिति इति सूत्रेण तत्र टी लोपः टेः लोपः उडुलोमन् इति तस्य टी अस्ति अन् टी इत्युक्ते भवन्तः स्मरन्तु एकवारं पुनरपि किमस्ति अचो अन्त्यादि टी अर्थात् अन्तिम उडुलोमन् शब्दस्य अन् इति भागः तत्र टी भवति तर्हि उडुलोम इति भवति अनन्तरं तत्र किं भवति वदतु न अग्रे किमपि नास्ति तत्र टिलोपः भवति चेत् किं भवति उडुलोम इति भवति उडुलोम इति प्रातिपदिकं भवति अकारान्तप्रातिपदिकं भवति तस्मात् पुनः बहुत्वविवक्षा अस्ति खलु तर्हि जस् प्रत्ययः जस् प्रत्ययः उडुलोम जस् उडुलोम अस् उडुलोमास् सकारस्य ऋत्वे विसर्गे उडुलोमाः इति रूपं प्रक्रिया अनन्तरं वयं गणे कोऽपि स्थापयति अग्रे अग्रिमं सूत्रमस्ति तत्र उडुलोमान् इति अस्ति तत् तस्य एवं दर्शयितुं तत्र तस्य द्वितीया बहुवचनं दत्तमस्ति तत्र अर्थात् तत्र बहुवचने एवमेवं भवति तत्र एतस्य रूपं किं भवति औडुलोमिः इति भवति एकवचने औडुलोमिः इति भवति कारणं
आदिवृद्धये औडुलोमिः इति भवति। औडुलोमिः, औडुलोमी, उडुलोमाः इति उडुलोमः शब्दरूपं काम्प्लिकेटेड् भवति। औडुलोमिः, औडुलोमी, औडुलोमी उडुलोमाः उडुलोमाः इति बहुत्व विवक्षायां प्रत्ययः भिन्नः। तर्हि तत्र तत्र बहुवचनं सर्वदा अकारान्त बहुवचनं भवति। अकारान्त प्रातिपदिकस्य बहुवचनं भवति। यदा उडुलोमाः, उडुलोमान्, उडुलोमैः, उडुलोमेभ्यः एवमेवं चलति। उडुलोमानाम्, उडुलोमेषु इति बहुवचनं चलति। औडुलोमिः, औडुलोमिन् इति प्रथमा द्वितीया चलति सर्वत्र, अर्थात् सर्वविभक्तिषु इति तत्र अस्ति। एवं केचन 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 शब्दरूपाः एवमपि सन्ति, अर्थात् प्रथमा अनन्तरं तत्र पश्यतु एवं किं नाम, अर्थात् एकवचने द्विवचने इकारान्तत्वं, बहुवचने अकारान्तत्वम्। एकवचने द्विवचने इकारान्तशब्दः तत्र, अनन्तरं अनन्तरं तत्र गच्छति चेत् पुनः किं भवति, अकारान्तशब्दः भवति। एवं भवति, कुत्रचित् भवति, केषुचित् शब्दरूपेषु एवम् अस्ति। तत् अस्माभिः ज्ञातव्यम्। तर्हि उडुलोमान् इति वार्तिके बहुषु इति किमर्थम् इति प्रश्नः। वार्तिके बहुषु इति किमर्थं, बहुषु इति शब्दस्य प्रयोगः किमर्थं कृतः? तर्हि तत्र एकवचन द्विवचन व्यावृत्तिनिमित्तम्। एकवचने अयं प्रत्ययः न, द्विवचनेपि अयं प्रत्ययः न, केवलं बहुवचने अयं प्रत्ययः भवति इति भवति। अन्यथा बहुषु इति प्रयोगः यदि तत्र न कृतः तर्हि किं भवति, एकवचने द्विवचने सर्वत्र एतद् भवति स्म। तेन कारणेन तद् मा भवतु इति कृत्वा तत्र किमस्ति, तत्र बहुषु इति प्रयोगः कृतः। तेन कारणेन एकवचनेपि अयम् अप्रत्ययः न भवति, द्विवचनेपि अयम् अप्रत्ययः न भवति। तेन तत्र प्रत्युदाहरणं दर्शितं। प्रत्युदाहरणं दर्शितं किम्, औडुलोमिः इति प्रत्युदाहरणम्। औडुलोमिः इति प्रत्युदाहरणं। तत्र औडुलोमिः इति रूपं पुनः प्रक्रियादृष्ट्या वयं वाक्वादिभ्यश्च वा अग्रिम उदाहरणेषु वयं पश्यामः। तथापि भवतां सौकर्याय अहं तत्र केवलं वदामि, उडुलोम्नः अपत्यम् इत्यर्थे बाह्वादिभ्यश्च इति सूत्रेण, तत्पूर्वमेव मया उक्तं, बाह्वादि एकं सूत्रमस्ति, तद् अग्रे वयं पठिष्यामः। तत्र किं भवति, तर्हि उडुलोम, उडुलोमन् इञ् प्रत्ययः भवति। कः प्रत्ययः, इञ् प्रत्ययः भवति। उडुलोमन् इञ्, ञकारः इत् अस्ति, तत्र ञकारः इत् अस्ति इति कृत्वा आदिवृद्धिः भवति तद्धिदेष्वचामादेः। तर्हि औडुलोमन् इति भवति। किं भवति, औडुलोमन्, औडुलोमन् इ, औडुलोमन् इ, नस्तद्धिदे इति सूत्रेण अन्, तस्य लोपः भवति, अन्तिम टेः लोपः भवति। तर्हि औडुलोम इ, औडुलोम इ, औडुलोमि, सुप्रत्ययरुत्ते विसर्गे औडुलोमिः इति रूपं भवति। औडुलोमिः इति रूपं भवति। तद् वयम् अनन्तरं पश्यामः। तत् पुनः विस्तृतरीतेन तद् विस्तृतरूपेण अग्रे तत् सूत्रं पठितुम् आगच्छति, तदा वयं तस्मिन् सन्दर्भे तस्मिन् विषये चिन्तयामः। औडुलोमिः इति प्रत्युदाहरणदृष्ट्या एतत् पश्यतु, किमर्थं बहुषु इति प्रयोगः कृतः। सर्वत्र गोरजादिप्रसङ्गे यत् इति अपरं वार्तिकम्। एतस्मिन् गणे अन्तिमं वार्तिकम् एतदस्ति। सर्वत्र गोः अजातिप्रसङ्गे यत् इति। सर्वत्र गोः अजातिप्रसङ्गे यत्, तत्र एवमस्ति, तत्र अत्र सर्वत्र अस्ति एतत्, अर्थात् केवलम् एकत्र इति नास्ति, सर्वत्र गो शब्दस्य प्रयोगः यत्र यत्र भवति तत्र तत्र। अनन्तरम् अपत्यार्थः अपि अत्र केवलम् अपत्यार्थः इति नास्ति, तद् दर्शयितुमेव सर्वत्र इति दत्तमस्ति। मनोरमाकारः वदति, मनोरमायां विवरणं स्यात्। अत्र पश्यतु, मनोरमा वदति लोम्नः अपत्येषु इति पूर्ववार्तिकात् अपत्यग्रहणानुवृत्तिनिवृत्त्यर्थं सर्वत्र ग्रहणम्। अत्र किम् अनुवृत्तिः नास्ति, अपत्य इति अनुवृत्ति अत्र नास्ति। तस्य निवृत्त्यर्थं किमस्ति, सूत्रे वार्तिके कः शब्दः, सर्वत्र इति शब्दः। तत्र लोम्नः अपत्येषु इति
पूर्ववार्तिकात् अपत्यग्रहण अनुवृत्ति निवृत्त्यर्थम् अर्थात् अनुवृत्ति मा भवतु इति कृत्वा अनुवृत्ति निवृत्ति निमित्तं सर्वत्र ग्रहणम् अर्थात् तद् एकम् एवं चिन्तनीयं। तदनन्तरम् अपत्ये तदन्येषु च प्राग्दीव्यतीयेषु अर्थेषु गोशब्दाद् अजादिप्रत्यय प्रसंगे गोशब्दाद् अजादिप्रत्यय प्रसंगे सति यत् प्रत्ययः वाच्यः इत्यर्थः। तत्र गोशब्दः यदि अजादिप्रत्ययः भवति यदा उदाहरणम् अजादिप्रत्ययः इति यदा यदा चतुर्थी पंचमी एकवचनम् इति चिन्तयतु अथवा सप्तमी एकवचनम् इति चिन्तयतु। तर्हि किं भवति? सप्तमी एकवचने किं रूपं भवति? गोशब्दस्य गवि गवि इति शब्दः। तर्हि तत्र कः प्रत्ययः? ङि प्रत्ययः। गो ङि ङि इति अजा ङि इति दृश्यते चेदपि ङकारस्य संज्ञालोपः भवति, तत्र अवशिष्यते इ। तर्हि अयं शब्दः गवि इति शब्दः अजादिप्रत्ययः अर्थात् तत्र अजादिप्रत्ययः अस्ति। तदेव अजादिप्रसङ्गे इति उक्तम्। यदा गोभ्यः इति दृश्यते गोभ्यः सो अजादि नहीं है, तद् अजादि नास्ति। तर्हि अत्र गवि इति अनन्तरं पश्यतु कुत्र यदा वयं ङस् प्रत्ययः गावः इति गवाम् इति तत्र सर्वत्र अजादिप्रत्ययाः भवन्ति। यत्र यत्र गोशब्दस्य अजादिप्रसङ्गः भवति तत्र तत्र किं भवति? गवि भवम् पश्यतु गवि भवम् अथवा गोः आगतम् गवि भवम् गोः आगतम् इत्यादि विग्रहः इति। तत्र उभयत्रापि गवि भवम् तत्र गवि वस्तुतः अजादिप्रत्ययः अर्थात् गो इ अस्ति तत्र गवि इति। अनन्तरं गोः आगतम् गोः इत्युक्ते तत्र पंचमी गोः आगतम्। तर्हि गोः आगतम् इत्यत्र ङस् प्रत्ययः अथवा षष्ठी मध्ये भवति चेदपि ङस् प्रत्ययः अस् प्रत्ययः भवति। तर्हि गोः आगतम् इति सोऽपि शब्दः किं भवति? सोऽपि शब्दः अजादिप्रत्ययः। तर्हि एतादृशप्रत्ययाः यत्र भवन्ति तत्र तस्मात् प्रत्ययात् तादृशप्रत्ययान्त गोशब्दात् अपत्याद्यर्थेषु प्राग्दीव्यतीयेषु अर्थेषु किं भवति? यत् प्रत्ययः भवति। यत् प्रत्ययः यत् इति प्रत्ययः भवति। तकारस्य इत्संज्ञालोपः भवति, यकारः अवशिष्यते। स्पष्टः जातः इति मन्ये। सर्वत्र इत्युक्ते सर्वेषु प्राग्दीव्यतीयेषु अर्थेषु अजादिप्रसङ्गे इत्युक्ते गोशब्दात् यदि अजादिप्रत्ययः भवति अजादि इत्युक्ते स्वरादिप्रत्ययः भवति चेत् किं भवति? स्वरादिप्रत्ययः भवति चेत् तत्र अपत्याद्यर्थेषु यत् प्रत्ययः भवति इति। उदाहरणं प्रति गच्छामः। गव्यम् गव्यमिति शब्दः बहु प्रसिद्धः शब्दः। पञ्चगव्यम् इत्यादिकं भवन्तः जानन्ति। गव्यम् इति शब्दः तत्र गवि भवम् इत्यर्थे गवि भवम् इत्यर्थे किं भवति? गवि भवम् अथवा गोः आगतम् गवि भवम् अथवा गोः आगतम् इत्याद्यर्थेषु तत्र प्रत्ययः भवति। गोशब्दात् यत् प्रत्ययः गोशब्दात् यत् प्रत्ययः गो यत् तकारस्य संज्ञालोपः गोय किं भवति? एकः प्रश्नः भवतां पुरतः। अग्रिमसन्धिः कथं भवति? गोय इति स्थिते गव्य अवादेशः भवति। केन सूत्रेण? अवङ्स्फोटायनस्य वान्तोयि प्रत्यये इति सूत्रमस्ति। यत् यकारादिप्रत्ययः परे अस्ति चेत् वान्तः आदेशः भवति। वान्तोयि प्रत्यये इति सूत्रेण तत्र किं भवति? अवादेशः।